अस्य श्रीरुद्राध्यायप्रश्नमहामन्त्रस्य अघोरर्हि अनुष्टुप्छन्दः सङ्घर्षणमूर्तिस्वरूपो योऽसावाधित्यः परमपुरुषः स एष मृत्युञ्जय रुद्रो देवता। नमः शिवायेति बीजम् शिवधरायेति शक्तिः नमः सोमायेति किलघम् सोमास्कन्धप्रसादसिद्ध्यर्थे जपे विनियोगः अदकरन्यासः अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः दर्शपूर्णमासात्मने तर्जनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरूढपशुबन्धात्मने अनामिकाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः सर्वक्रत्वात्मने करतलकरपृष्ठाभ्यां नमः अद अंघन्यासः अग्निहोत्रात्मने हृतयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै वषढे निरूढपशुबन्धात्मने कवचाय हुं ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषढ सर्वक्रत्वात्मने अस्त्राय फट् ॐ भूर्भुवस्सुवरोम् इति दिग्बन्धः ध्यानम् आपाधाळनभस्थलान्तभुवनब्रह्माण्डमाविस्फुरज्योतिस्फाटिकलिङ्गमौलिविलसत् पूर्णेन्दुवान्धामृतैः अस्तोघाप्लुतमेघमीशमनिशं रुद्रानुवागाञ्जभन् ध्यायेदीप्सितसिद्धये ध्रुवपदं विप्रोऽभिषिञ्चेच्छिभम् पीडं यस्य धरित्री जलतरकलशं लिङ्गमाकाशमूर्तिं नक्षत्रं पुष्पमाल्यं ग्रहगणकुसुमं चन्द्रवन्यर्कनेत्रम् कुक्षिः सप्तसमुद्रं भुजगिरिशिखरं सप्तपातालपादं वेदं वक्त्रं षडङ्गं दशदिशि वसनं दिव्यलिङ्गं नमामि। ब्रह्माण्डव्याप्तदेहाबसिदहिमरुझा भासभानाभुजङ्गैः कण्ठे कालाकबर्धा कलितशशिकला चण्डकोदण्डहस्ताः त्र्यक्षारुद्राक्षमाला प्रकटितविभवाः शाम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवाः न प्रयच्छन्तु सौख्यम्। ॐ गणानां त्वा गणपतिं ववामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनः शृण्वन्नोतिभिः सीदसादनम्। ॐ श्रीमहागणपतये नमः। ॐ चञ्झमे मयच्च मे प्रियञ्झ मेनुकामश्च मे कामश्च मे सौमनसश्च मे
भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे द्रविणं च मे यन्दा च मे धर्ता च मे क्षेमच्च मे धृतिश्च मे विश्वं च मे महच्च मे संविच्च मे ज्ञात्रं च मे सूच्च मे प्रसूच्च मे क्षीरं च मे लयच्च मरुधं च मे यक्ष्मं च मे नामयश्च मे जीवादुश्च मे दीर्घायुत्वं च मे नमित्रं च मे सुखं च मे शयनं च मे सूषा च मे सुदिनं च मे ओम शांति शांति शांति। हर हर नमः पार्वती पतये। हर हर महादेव। शिवं बभूवते धनुः शिवाशरव्या या तवतया नो रुद्रमृडया या ते रुद्रशिवा तनूरघोरा पापकाशिनी तयानस्तनुवाशं तमया गिरिजन्ताभिजागशीः यां शृङ्गिरिजन्तहस्ते बिभृष्यस्तवे शिवाङ्गिरित्रतां गुरुमाहितं सेः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाक्षा वदामसि यथा नः सर्वमिज्जगदग्क्ष्मगुं सुमना असत् अध्यवोचदधिभक्ता प्रथमो दैव्यो विषद् अहीदिश्च सर्वाञ्जम्भयन् सर्वाश्च गातुधान्यः अगम्यस्ताम्रो अरुणौ तवभ्यः सुमङ्गलः ये देवानन्दुद्रा अभिरो दिक्षुश्रुतात् सहस्रशो वैशाखं हेडवीमहे असंज्यो सर्पतिनीलग्रीवो विलोहितः उदैनं गोपा अदृशन्नदृशन्नुतः अद्यः उदैनं विश्वाभूतानि सदृष्टो मृडजादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीधुषे अथो एतस्य सत्त्वानो हन्तेभ्यो तनं नमः प्रमुञ्च धन्वनस्त्वमभयोदाग्नयोद्याम् याश्च ते हस्तगिषवः पदाता भगवो ममा अवतत्यधनुस्त्वगं सहस्राक्षशते शुधे निहीत्य कल्याणां मुखाशुभो नः सुमना भव विज्यन्दनुः कवर्दिनो विशल्यो बाणवागम् उत अनेशन्नस्तेषव आभुरस्य निषङ्गतिः याते हेतृम्मे दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वागिधायानाथताय कृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तपधन्वने परिते धन्वनो हेतिरस्मान् वृणक्व विश्वतः अथो यदिषुधिस्तवाने अस्मन्निधेहितं नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतगे नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतगे नमो नमः स्वस्मिञ्जनागत्युषीमते वथीनां पतगे नमो नमो बभ्लिषाय विव्याधिनेन्नानां पतगे नमो नमो हरिकेशायोपवीतिने मुष्टानां पतगे नमो नमो भुवस्य हेत्यै जगतां पतगे नमो नमो रुद्राय दताविने क्षेत्राणां पतगे नमो नमः सूताय हन्द्याय वनानां पतगे नमो नमो रोहिताय स्तपतगे वृक्षाणां पतगे नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतगे नमो नमो भुवन्तगे वालिवस्कृताय औषधीनां पतगे नमो नमो उच्चैर्घोषाय कन्तगदेवत्तीनां पतगे नमो नमः कृष्णवीताय धावते सत्त्वनां पतगे नमः नमः सहमानाय निर्व्याधिनः व्याधिनीनां पतगे नमो नमः ककुभाय निषङ्गिणस्तेनानां पतगे नमो नमो निषङ्गिणैषधिमते तस्कराणां पतगे नमो नमो वञ्चते परिपञ्चते स्तायूनां पतगे नमो नमो निचेतवे परिचरायारण्यानां पतगे नमो नमः स्रगाविभ्योऽधिकागं सत्यो मुष्णतां पतगे नमो नमो शिवस्यो नक्तञ्जरद्यप्रगन्तानां पतगे नमो नमो विष्णेशिने गिरिजराय गुरुञ्जानां
पदगे नमो नम ईशमभ्यो तन्वाविभ्यश्च वो नमो नमः तन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः गच्छद्भ्यो विसर्जद्भ्यश्च वो नमो नमोऽस्त्यभ्यो विद्यद्भ्यश्च वो नमो नमः सीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविद्धन्तेभ्यश्च वो नमो नमो गणाभ्यस्त्रगं हतेभ्यश्च वो नमो नमो वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यः विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्गृहीतभ्यश्च वो नमो नमस्तक्षभ्यो रथकालेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः पूज्यष्टेभ्यः निषादेभ्यश्च वो नमो नमः शुकद्भ्यो दन्वगद्भ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रुतिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीडुष्टमाय च शुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च परिशीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च अधिकाय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च पदजाय च नमो मध्यमाय च मदर्थाय च नमो जगन्याय च बुद्धिनाय च नमः सोभ्याय च प्रतिसर्गाय च नमो याम्याय च क्षेम्याय च नमो वज्याय च हिल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय च वविन्दते च नमो वर्मिणे च वरूधिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो विष्णवे च प्रमृशाय च नमो दूताय च प्रहिताय च नमो निशङ्किने च क्षुधिमते च नमस्तीक्ष्णेशवे च युधिने च नमः स्वाविधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वश्याय च अवश्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च रुणाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रेवथाय च दूरेवथाय च नमो हन्ते च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च गौर्याय च नमः पाद्याय च वाद्याय च नमः प्रकरणाय च उत्तरणाय च नमः साध्याय च लाभ्याय च नमः षष्ट्याय च फेन्याय च नमः शिरत्याय च प्रवाह्याय च नमैलिन्याय च प्रपथ्याय च नमः विजंसिताय च क्षयनाय च नमः कपब्दिने च कुलस्तके च नमो गोष्ठ्याय च कृत्याय च नमः स्तन्व्याय च केह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्ट्याय च हरित्याय च नमो लोप्याय च लोप्याय च नमः पूर्व्याय च सोऽप्याय च नमः पद्याय च पर्णशद्याय च नमो बगुरमाणाय च विघ्नते च नमः आख्यतते च प्रख्यतते च नमो वाक्यरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्नुत्केभ्यो नमः निर्हतेभ्यो नमः आमीवत्केभ्यः द्रावे अन्धस्पदे दरिद्रण्डीललोहिता येषां पुरुषाणामेषां पशूनां माभे
येषां किञ्चनामवत् या ते रुद्रशिवा तनो शिवा विश्वाभभेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागन् रुद्राय तपसे कपद्दिने क्षयद्वीराय प्रभरामहे मतिं यथा नश्यमतद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो मयस्कृति क्षयद्वीराय नमसा विधेमते यच्छञ्जयाश्च मनुरागिजे पिता ततस्यामतवरुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मान उक्षन्दमुदमानवुक्षितं मानो वधीष्पितरं मोदमातरं प्रियामानस्तनुवो रुद्रडीर्षः मानस्तोकेतनगे मान आयुषिमानो गोषिमानो अश्वेषुरीर्षः वीरान्मानो रुद्रभावितो वदीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्नमुतपूरुषघ्ने क्षयद्वीरागसं नमस्मे ते अस्तु रक्षाजनो अधिकदेव ब्रूह्यताजनः शर्म यच्छद्विपरिघाः स्तुहि श्रुतं कत्तसदं युवानं मृगन्न भीममुपहत्नुमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्यव बन्धुसेनाः परिणो रुद्रस्य हेतृवृणत्वपरित्वेषस्य दुर्मतिरखायोः अवस्थिरामगवध्यस्तनुष्षमीढस्तोकायतनयाय मृडया मीढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कर्तिं वसानमाचरपिनाकं बिभ्रदागहि विगिरितविलोकितनमस्ते अस्तु भगवः यास्ते सहस्रगं हेतयोऽन्यमस्मन्निव बन्धुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रयोगे रुद्रादिभूम्यां तेषाकं सहस्रयोजने वधन्वानि तन्मसि अस्मिन्महत्यन्मवेन्दरिक्षे भवाधि नीलग्रीवाश्चितिकण्ठाः शर्वा अधः क्षमाकराः नीलग्रीवाश्चितिकण्ठादिवगन्धुद्रा उपश्रुताः ये वृक्षेषु तस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखातर्कपद्दिनः ये अन्येषु विविध्यन्ति पात्रेषु विपदवजनान् ये पथां पथि रक्षय ऐलभृदायव्युदः ये तीर्थानि प्रचरन्ति सृकावन्दो निषङ्गिणः जगेतावन्दश्च भूयावंसश्च दिशो रुद्रावितस्थिरे तेषां सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिव्येषामन्नं वातो वरिषमिषवस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोद्वास्तेभ्यो नमस्ते नो मृषयन्तु ते यन्दिक्मो यश्च नो द्वेष्टितं वोजं वे ददामि त्र्यम्बकें यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयत्मामृतात् यो रुद्रोऽग्नं योऽप्सुग ओषधीषिगो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमोऽस्तु तमुष्टुहि यस्सुषुः सुधन्वायो विश्वस्य क्षयदिवेशजस्य यक्ष्वामहेसौ मनसाय रुद्रन्नमो देवमसुरन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजो युगं शिवाभिमर्शनः ॐ शान्तिः शान्तिः शान्तिः